हरि ओम। देहि सौभाग्यम आरोग्यम देहि मे परमं सुखम रूपम देहि जयम देहि यशो देहि दुसोजहि। उपस्थिताः समेपि श्रोतारः आचार्याः विद्वांसः संयोजकाः संरक्षकाश्च। अद्य हम पुनः वाक्यपदीयस्य ब्रह्मकाण्डं पाठयितुं भवतां समेषां पुरतः उपस्थितोऽस्मि। यथा अहं स्मरामि यदद्य 79 इति कारिकातः आरभ्य 80 इति कारिकां यावत् अर्थात् कारिकाद्वयस्य व्याख्यानम् अद्य पुनः अहं यथामति करिष्यामि। तत्र इतः पूर्वं कारिकाद्वयेन इदमुपस्थापितं यद् ध्वनिः संस्कारकः, शब्दसंस्कारकः ध्वनिः। तत्र वादत्रयम् उपस्थापितवान् यद् विषयस्य संस्कारः कर्तव्यः, इंद्रियस्य संस्कारः कर्तव्यः, विषयस्य संस्कारः कर्तव्यः, इंद्रियस्य संस्कारः कर्तव्यः अथवा विषयेन्द्रिययोः उभयोः संस्कारः कर्तव्यः। एतद् विषये पक्षत्रयम् उपस्थापितवान् आचार्यः। तत्र कस्यचिदाचार्यस्य मतमस्ति यत् विषयस्यैव संस्कारः कर्तव्यः, अन्यस्य मतं विद्यते यद् इन्द्रियस्यैव संस्कारः कर्तव्यः। तृतीयं मतं विद्यते यद् विषयेन्द्रिययोः उभयोः संस्कारः कर्तव्यः। तत्र प्रत्येकेषाम् आचार्याणां स्वकीयम् अनुभवं स्वकीयश्च तर्कः विद्यते। येनानुभवेन येन तर्केण च इदं साधयति यद् संस्कारः कस्य कर्तव्यः। तत्र पूर्वं प्रथमं पक्षम् उपस्थापयति यद् इन्द्रियस्यैव संस्कारः कर्तव्यः। तदेव कथयति यद् इन्द्रियस्यैव संस्कारः समाधान अंजनादिभिः विषयस्य तु संस्कारः तद्गन्धप्रतिपत्तये। पद्ये अस्मिन् मतद्वयं निरूपितं वर्तते। एकं मतम् इन्द्रियस्यैव संस्कारः, अपरं मतं विषयस्य संस्कारः। तत्र यद् प्रथमं मतं विद्यते इन्द्रियस्यैव संस्कारः समाधान अंजनादिभिः, समाधानेन इन्द्रियस्य संस्कारः कर्तव्यः अथवा अंजनेन कज्जलेन वा सुरमादि विशेषेण वा इन्द्रियस्य संस्कारः कर्तव्यः। अत्र संस्कारकं यद् विद्यते तद्विधमस्ति। एकमस्ति लौकिकम्, अपरमस्ति अलौकिकम्। एवमेव इन्द्रियाणि अपि द्विविधानि भवन्ति। बाह्य इन्द्रियाणि अंतर इन्द्रियञ्च। अंतर यद् इन्द्रियं विद्यते तद् मनः अस्ति। बाह्य इन्द्रियाणि पंच ज्ञानेन्द्रियाणि पंच कर्मेन्द्रियाणि सन्ति। तत्र संस्काराय कारणद्वयमुक्तं, समाधानीति अंजनादिभिः इति। अंजनमिति कज्जलमिति वा। तत्र कज्जलं यद् विद्यते तच्च लौकिकं, समाधानं च यद् विद्यते तद् अलौकिकमस्ति। यतोहि कश्चनपि मनुष्यः यद् सत्कर्मणः प्रवृत्तिमिच्छति
तदा सः जनः अवश्यमेव या तस्य जनस्य विचारः अवश्यमेव संशोधनीयः भवति। अर्थात मानसिकाः ये विकाराः ते विकाराः यदा दूरीभवन्ति तदा एव सः सम्यक् कार्यं करोति। तदेवं समाधान इति। समाधानेन इत्यनेन किं भवति? समाधान इति पदेन चित्तस्य एकाग्रता, समाधानमिति पदेन चित्तस्य एकाग्रता लक्षणं समाधानं विवक्षितमस्ति। तो चित्तस्य एकाग्रता लक्षणं समाधानं विवक्षितं। चित्तस्य एकाग्रता लक्षणेन समाधानेन मनसः इन्द्रियस्य संस्कारः भवति। बाह्यानि ज्ञानेन्द्रियाणि सन्ति, तेषां ज्ञानेन्द्रियाणां मनसः चित्तस्य एकाग्रता लक्षणेन संस्कारः न भवति, किन्तु मनसः इन्द्रियस्य संस्कारः भवति समाधानेन। अतः एकं कारणम् उक्तं। द्वितीयम् उक्तम् अंजनादिभिः। अंजनं कज्जलमिति। लोके सुरमा विशेषः इति प्रसिद्धः। गंगोदकेन गोमूत्रेण त्रिफलोदक प्रभृति द्रव्यैः इन्द्रियस्य बाह्य ज्ञानेन्द्रियाणां संस्कारः भवति। द्वितीय अस्य पद्यस्य द्वितीये पादे उक्तं वर्तते विषयस्य तु संस्कारः। प्रथमे पादे इन्द्रियाणां या इन्द्रियस्य संस्कारः कर्तव्यः। अंतरिन्द्रियं स्यात् बाह्य इन्द्रियं वा स्यात्, किन्तु इन्द्रियस्य संस्कारः कर्तव्यः। द्वितीय पादे विषयस्य संस्काराय कथयति। यद् विषयस्य तु संस्कारः। उदाहरणं दत्तं वर्तते तद्गन्ध प्रतिपत्तये इति दृष्टान्तपरमिदं वाक्यम्। अतः संस्कारेण किं भवति संस्कारेण? एतत् सर्वं दृष्टान्तेनैव प्रतिपादयति आचार्यः यद् तद्गन्ध प्रतिपत्तये इति। तात्पर्यमस्य इदं विद्यते यद् किं भवति, संस्कारेण किं भवति, यदा इन्द्रिये कश्चन दोषः, इन्द्रिये यदि कश्चन दोषः विद्यते चेत् तदा तस्य इन्द्रियनिष्ठस्य दोषस्य वारणं भवति। इन्द्रियदोषवशात् यदि कश्चन जनः रात्रौ न सम्यक् पश्यति, तस्य संस्कारेण गोमूत्रादि गोमूत्रादि कज्जलादिरूपे कज्जलेन वा यदि तस्य संस्कारः भवति चेत् रात्रौ अपि सः जनः सम्यक् पश्यति, सम्यक् दर्शनं भवति, सम्यक् ज्ञानं भवति। तस्य संस्कारस्य इदं फलम्। एवमेव समाहितस्य सूक्ष्म अव्यवहित विप्रकृष्ट वस्तूनामपि दर्शनं जायते। कुतः? एकाग्रता लक्षणेन मनसः इन्द्रियस्य यदा संस्कारः भवति। विषयस्य संस्कारस्य इदं तात्पर्यं यद् यथा नवसरावः, नवसरावे गन्धस्य प्रतिपादनं गन्धस्य उत्पादनं भवति। तत्र गन्धस्य ज्ञानं भवति।
तो नवसरावादेः द्रव्यस्य यो गन्धः तस्य गन्धस्य समुद्बोधाय तद्गन्धस्य समुद्बोधाय संस्कारः प्रकल्प्यते न तो तत्र इंद्रियस्य। अतः लोकव्यवहारे द्विधा व्यवहारः दृश्यते। कदाचित् इंद्रियस्य संस्कारस्य दृष्टान्तः दृश्यते, कदाचित् विषयस्य संस्काराय विषय संस्कारस्य वा दृष्टान्तः दृश्यते लोके। तात्पर्यमिदमस्ति अस्य पद्यस्य इदं प्रतिपादयितुमिच्छति आचार्यः यद् चित्तस्य समाधानमिति समाधान इंद्रियस्यैव संस्कारः इति तु स्पष्टं वाक्यं। यद् संस्कारः इंद्रियस्यैव कर्तव्यः। संस्कार पदेन कस्य ग्रहणमिति गतदिवसे अहम् उक्तवान् अस्मि यत् यस्मिन् कारणे, पुनः कथयामि, यस्मिन् कारणे या अथवा यत् कारणं यस्य कार्यस्य कृते निश्चितमस्ति, यद् अनेन कारणेन इदं कार्यं भवति, इदं कार्यं जायते। तो यस्य कार्यस्य यत् कारणं निश्चितं ते तस्मिन् कारणे यद् तद् कार्योत्पादन सामर्थ्यं न भवति, तत्कार्योत्पादन सामर्थ्यं न भवति चेत् तदा तस्य सामर्थ्यस्य उत्पादनं, तस्य सामर्थ्यस्य समुद्भावनम् अपूर्वायाः शक्तेः आधानमेव संस्कारः भवति। येन कारणेन यत् कार्यं जायते निश्चितमस्ति ययोः कार्यकारणभावः, तथापि यदि तेन कारणेन तत्कार्यं नोत्पद्यते चेत् तस्मिन् कारणे अपूर्वायाः शक्तेः आधानमेव संस्कारः। अथवा प्रसुप्तस्य संस्कारस्य जागरणमेव संस्कारः। संस्कारः प्रसुप्तः अस्ति अंतःकरणे चेतसि। यह प्रसुप्तः संस्कारः तस्य प्रसुप्तस्य संस्कारस्य समुद्भावनम् एव संस्कारः भवति। अथवा तृतीयं कारणं दत्तं वर्तते यद् कार्यकारणयोः समवधानं विषयेन्द्रिययोः सम्बद्धं, विषयेन्द्रिययोः समवधानम् एकस्मिन् कार्यकारणयोः एकस्मिन् अधिकरणे समवधानमेव संस्कारः इति। तत्र समाधानरूपं यः संस्कारः तेन साधनेन मनसः संस्कारः भवति। मनरूपस्य इन्द्रियस्य संस्कारः भवति। यतोहि मनसः पंचभूमयः भवन्ति, पंच अवस्थाः भवन्ति। योगशास्त्र दृष्ट्या क्षिप्त विक्षिप्त मूढ़ निरुद्ध एकाग्र इति मनसः पंचवस्थाः भवन्ति, पंचभूमयः भवन्ति। योगशास्त्रे क्षिप्त विक्षिप्त मूढ़ निरुद्ध एकाग्र इति। तत्र मनसः अंतिम अवस्था विद्यते एकाग्रतावस्था। एकाग्रतावस्थायां यदा मनः भवति तदा एव मनः संस्कारितं मनः इत्युच्यते। यदा क्षिप्त विक्षिप्त मूढ़ इति अवस्था त्रयं विद्यते तदा जनाः कथयन्ति अयं संस्कारी नास्ति। अतः मनसः इन्द्रियस्य सः एव संस्कारः यद् तत् मनः
एकाग्रता लक्षणं प्राप्नुयात्। तो अतः समाधानमिति चित्तस्य एकाग्रता। एकाग्रता इत्यनेनापि इदं तात्पर्यं यद् यस्मिन् वस्तुनि यस्मिन् द्रव्ये यस्मिन् विषये वा चित्तस्य एकाग्रता चित्तस्य संबंधः यस्मिन् द्रव्य वस्तुनि पदार्थे विषये वा चित्तस्य संबंधः तदतिरिक्तस्य तदानीन्तनकाले तदतिरिक्तस्य ज्ञानाभावः एव चित्तस्य एकाग्रता। उक्तम योग सूत्रे देशबन्धः चित्तस्य धारणा। देशबन्धः चित्तस्य धारणा इत्यत्र अस्य योग सूत्रस्य इदमेव तात्पर्यं यद् देशे स्थाने अर्थात यस्मिन् स्थाने चित्तं सन्निहितम् अस्ति तदतिरिक्तस्य ध्येयवस्तुना ध्येयं यदवस्तु तदतिरिक्तस्य यदा ज्ञानं न भवति तदा एव चित्तस्य एकाग्रता। ध्येयवस्तुनः अतिरिक्तस्य वस्तुनः ज्ञानं न भवति। ध्येयं यदवस्तु तदतिरिक्तस्य ज्ञान विषयता तदानीन्तन काले न भवति चेत तदेव भवति सा एव भवति चित्तस्य एकाग्रता। अथवा अंतःकरणस्य मनस बहिरेन्द्रियेण संयोग विशेषः एव समवधानम् अंतःकरणस्य चित्तस्य मनसः बहिरेन्द्रियेण पंच ज्ञानेन्द्रियेण अथवा कर्मेन्द्रियेण वा संबंध विशेषः एव समवधानम्। तच्च समवधानम् अलौकिकम्। तच्च समवधानं किमस्ति? अलौकिकम् अस्ति। युक्तानां युञ्जानानां वा योगिनां तच्च समवधानं युक्तानां युञ्जानानां योगिनाम् एव भवति। द्रव्य दृष्टीनां ऋषीणां चैव भवति। समाधानेन अतिसायितं तेषां चक्षुः सूक्ष्म अतीन्द्रियः सूक्ष्मम् अथ च अतीन्द्रियं यदवस्तु तस्यापि ज्ञानं करोति। यथा धर्माधर्मयोः ज्ञानं। धर्माधर्मयोः ज्ञानं सामान्य रूपेण प्रत्यक्षात्मकं न भवति। धर्मस्य प्रत्यक्षात्मकं ज्ञानं न भवति न वा अधर्मस्य, यतो हि अतिसूक्ष्मत्वात्। किन्तु समाधानेन अतिसायितं येषां चक्षुः भवति तेषां सूक्ष्म अतीन्द्रिय धर्माधर्मादि दर्शन समर्थं भवति। अथ च यथा वयम् अनुभवामः यद् पुरतः घटः राजते, किन्तु यदि अस्माकं चक्षुरेन्द्रिय घटयोः मध्ये व्यवधानम् अस्ति चेत घटस्य ज्ञानं न भवति। घटः चक्षुरेन्द्रियजन्य ज्ञान विषयः न भवति। एवमेव एषां ऋषीणां अतिशयितं चक्षुः विद्यते तेषां जनानां व्यवहित विप्रकृष्ट वस्तु दर्शन समर्थं च भवति। द्वितीयं समाधानं विद्यते यद् लौकिकं सर्वेषु जनेषु प्रसिद्धं लौकिकं समाधानं विद्यते प्रत्यक्षमात्रं प्रति कारणं भवति।
प्रमादिवशात् मनसः अनवधाने, प्रमादिवशात् मनसः अनवधाने विषयेन्द्रिय संप्रयोगे, अर्थात इंद्रियस्य विषयेण सह यदि संयोगः न भवति चेत् तस्य विषयस्य प्रत्यक्षात्मकं ज्ञानमपि न जायते। अतएव उक्तं वर्तते आत्मा मनसा युज्यते, मनः इंद्रियेण इंद्रियमर्थेन ततः प्रत्यक्षम उपजायते। एकम आख्यानं विद्यते, एकम ख्यातम एव आख्यानमिदं सर्वे जानन्त्येव प्रसिद्धमिदम् आख्यानं यद् प्रियध्यानमग्ना शकुन्तला चित्तस्य एकाग्रता लक्षणेन, प्रियध्यानमग्ना शकुन्तला पुरो अवस्थितमपि ऋषिं दुर्वाससं न ददर्श, नापि तस्य शापवचः शुश्राव। प्रसिद्धमाख्यानकं प्रसिद्धमिदम् उदाहरणं यद् एकाग्रता लक्षणेन प्रियध्यानमग्ना शकुन्तला आसीत्। तदानीन्तनकाले शकुन्तलायाः ध्येय विषयः आसीत् दुष्यन्तः। यस्मिन् काले आश्रमस्य पुरतः, आश्रमस्य द्वार पुरतः या शकुन्तलायाः पुरतः ऋषिः दुर्वासा आसीत्, उपस्थितः आसीत् ऋषिः दुर्वासा। तदानीन्तनकाले शकुन्तलायाः ध्येय विषयः आसीत् दुष्यन्तः। अतः तस्य मनसः संबंधः दुष्यन्तेन सह आसीत्, चक्षुरेन्द्रियेण सह नासीत्। अतः न वा श्रवणेन्द्रियेण आसीत्। इदमेव कारणं यद् पुरोपस्थितमपि दुर्वाससं न ददर्श। ऋषिणा दुर्वाससा यं शापं दत्तवान् तत् शापवचः तत् शापवचनमपि न शुश्राव सा शकुन्तला। कारणमिदमेव आसीत्। इदमेव चित्तस्य एकाग्रता लक्षण रूपं समवधानं मनसः संस्कारः इति। एवं समाधानेन अंतःकरणस्य अंतःकरणेन युक्तस्य बहिरेन्द्रियस्य च संस्कारः भवति इति समाधान शब्देन भर्तृहरिः प्रतिपादितवान्। द्वितीयं कारणमुक्तम् अंजनादिभिः द्रव्यैः बहिरेन्द्रियस्यैव संस्कारः प्रख्यातः। अंजनादिभिः द्रव्यैः ज्ञानेन्द्रियाणामेव संस्कारः प्रोक्तः वर्तते आयुर्वेदादि शास्त्रे। यथा अंजनेन गोमूत्रेण गंगोदकेन वा चक्षुषः संस्कारः भवति। अंजनेन कज्जलेन गोमूत्रेण गंगोदकेन वा संस्कारः कस्य भवति? चक्षुषः एव संस्कारः भवति। त्रिफलोदकेन पित्तादि दोष दोषितस्य त्रिफलोदकेन पित्तादि दोष दूषितस्य रसनेन्द्रियस्य संस्कारः भवति। श्लेषमादि दोष दूषितस्य घ्राणेन्द्रियस्य नास्यादिभिः संस्कारः। श्लेष्मादि दोष दूषितस्य घ्राणेन्द्रियस्य संस्कारः गोमूत्रेण गंगोदकेन कज्जलेन न भवति।
नवाघ्राणेन्द्रियस्य संस्कारः त्रिफलोदकेन भवति। एवं सति समाधानेन अंजनादिभिश्च इंद्रियस्यैव संस्कारः भवति, न तो विषयस्य संस्कारः दृष्टः। विषयस्य संस्कारे तु संस्कृतत्व अविशेषात् दोष दूषित लोचनैः असंस्कृत इंद्रियैरपि ग्रहणं स्यात्, किंतु एवं न दृश्यते लोके। विषयस्य संस्कारे किम दूषितेन विषयस्य संस्कारेपि दूषितेन इन्द्रियेण तस्य ज्ञानं भवति न भवति, न लोके दृश्यते। अतः इन्द्रियस्यैव संस्कारः कर्तव्यः इति पक्षः आगच्छति। अपि च द्वितीयः दोषः, विषयस्य संस्कारे चक्षुषा संस्कृतेऽपि रूपे संस्कृतत्व अविशेषात् तस्य श्रोत्रस्यापि विषयत्वं स्यात्। यदि विषयस्य संस्कारः एव प्रत्यक्षात्मक ज्ञानस्य कारणं, तदा भवतु विषयस्य घटस्य संस्कारः, कथं न सः श्रोत्रेन्द्रियजन्य ज्ञान विषयः भवति। अतः अवश्यमेव इदं स्वीकर्तव्यं यद इन्द्रियस्यैव संस्कारः कर्तव्यः। एवं सति एकः पक्षः सुस्थिरः भवति यद इन्द्रियस्य संस्कारः कर्तव्यः। योगबल अपि च अलौकिकं यद समाधानं विद्यते, मनसः आन्तर्यदिन्द्रियं मनिति तस्य संस्कारापि चक्षुरादिवद इंद्रिये सूक्ष्म व्यवहित विप्रकृष्टादि विषय दर्शन सामर्थ्यातिशयः स्मर्यते एवं सैसा व्यवस्था जाता यद इंद्रियस्य संस्कारे इंद्रियस्यैव संस्कारः कर्तव्यः इति। तथा च अयं पक्षः सुस्थिरः यद इंद्रियस्य संस्कारः कर्तव्यः। द्वितीयः पक्षः विद्यते विषयस्य संस्कारः इति। विषयस्यापि संस्कारः भवति एकः पक्षः विद्यते, तदेव कारिकायाम् उक्तं विषयस्य च संस्कारः तद्गन्ध प्रतिपत्तये इति। विषयस्य तु संस्कारः तद्गन्ध प्रतिपत्तये। तात्पर्यमिदमस्ति यद नवसरावः नवीनः सरावः विद्यते, तस्य नवीनस्य सरावस्य उदकाभिषेकेण गन्धस्य उद्रेकः भवति। वृषतपन संतप्तमेदिन्या पृथिव्या विद्यते। पृथिव्या अर्थात वृष्टेः प्रारंभात् प्राक् यदा कालात् वृष्टिः प्रारभ्यते, ततः प्राक् मेदिनी इयं पृथिवी अतीव संतप्ता भवति। वृषराशिस्थः यः सूर्यः तेन सूर्येण अतीव संतप्ता भवति इयं मेदिनी। यदा वृष्टेः आरंभः प्रथम वृष्टिः यदा भवति तदा गन्धस्य ज्ञानं भवति तस्यां मेदिन्यां, तस्यां पृथिव्यां गन्धस्य जलस्य संसर्गे गन्धस्य ज्ञानं भवति। सः गन्धः कस्य वर्तते? इन्द्रियस्य, पृथिव्याः वा? तत्र मेदिन्याः एव गन्धः, नवसरावस्यैव सः गन्धः। यदि यतो हि
विद्यमानस्यैव वस्तुनः व्यंजको भवति। यह सर्वथा अविद्यमानः विद्यते तस्य न केनापि कारणेन तस्य व्यंजनं भवति। यदि अंधकारे पूर्वतः घटः न विद्यते चेत् दीपकसहस्रेणापि घटस्य व्यंजकत्वं समर्थाः न भविष्यन्ति। एवं सति यदि मेदिन्यां नवसरावेवा गन्धः न विद्यते तदा बिन्दुनिपातेनापि जलेन अभिषेके कृतेपि तद्गन्धस्य ज्ञानं न भविष्यति। नवासः गन्धः प्रसरति परितः प्रसरितो भविष्यति। एवं सति घ्राणसंतर्पणः अपूर्वः मेदुरसौभसञ्चारः दृश्यते अनुभूयते च। एवं सति संस्कृत द्रव्यगंध उपलम्भ अनुपलम्भ वैलक्षण्यं गृह्यमाणं विषयस्य संस्कारे सत्येव संगच्छते। इंद्रियस्यैव संस्कारे तु सकृदपि घ्राणेन्द्रिये संस्कृते उदकाभिषिक्त सरावगंधस्य इव अनभिषिक्त घटादिगंधस्यापि उपलम्भः संपद्येत, किंतु न तथा भवति। यदि इंद्रियस्यैव संस्कारः भवति चेत् इंद्रियस्यैव संस्कारः इति सिद्धान्तः विद्यते चेत् तदा सकृदपि घ्राणेन्द्रिये एकदापि यदि घ्राणेन्द्रियस्य संस्कारः जातः तदा तेनेन्द्रियेण उदक अभिषिक्त सरावगंधस्य इव अनभिषिक्त गंधस्यापि अनभिषिक्त घटादिगंधस्यापि उपलब्धि भवितव्या, किंतु लोके न तथा दृश्यते। तस्मात् इदमेव स्वीकर्तव्यं यद विषयस्यैव संस्कारः, विषयस्य तु संस्कारः तद्गन्ध प्रतिपत्तये इति। अतः प्रथमः पक्षः आगतः यद इंद्रियस्य संस्कारः कर्तव्यः, द्वितीयः पक्षः सुस्थिरः जातः यद विषयस्य संस्कारः कर्तव्यः। इदानीम् अग्रिमं पद्यं विद्यते। चक्षुषः प्राप्य कारित्वे तेजसा तु द्वयोरपि विषयेन्द्रिययोरिष्टः संस्कारः सक्रमो ध्वनेः। न हि केवलम् इंद्रियस्यैव संस्कारः कर्तव्यः न वा मात्र विषयस्यैव, किन्तु विषयेन्द्रिययोः उभयोः संस्कारः कर्तव्यः इति इदानीं प्रतिपादयति। यद् चक्षुषः प्राप्य कारित्वे तेजसा तु द्वयोरपि विषयेन्द्रिययोः इष्टः संस्कारः। अयं सिद्धान्तः वैयाकरणानां विषयेन्द्रिययोः संस्कारः इष्टः, उभयोः संस्कारः इष्टः। कथं तत्कारणं प्रतिपादयति। यत् चक्षुषः प्राप्यकारित्वे चक्षुरेन्द्रियस्य, चक्षुषार्थात् चक्षुरेन्द्रियं घटादि विषयं प्राप्य घटादि देशं गत्वा तद विषयं प्राप्येव प्रत्यक्ष जनकं भवति। घटस्य प्रत्यक्ष कारणं यत् चक्षुरेन्द्रियं तच्च चक्षुरेन्द्रियं विषय देशे गच्छति। चक्षुषः प्राप्यकारित्वे तेजसा तु द्वयोरपि, तेजसा अर्थात सूर्य प्रदीपादेः प्रकाशेन सहकारिणा विषयेन्द्रिययोः घटादि द्रव्यस्य विषयस्य चक्षुरादि इंद्रियस्य च द्वयोः संस्कारः कर्तव्यः।
संस्कारः इष्टः। संस्कारः किं? कः भवति संस्कारः? बहुधा मया उक्तम्। अंधकार आवरण प्रतिबंध विघात रूपः अनुग्रहः एव संस्कारः। अर्थात अंधकार रूपम यदावरणम यच्च प्रत्यक्षे प्रतिबंधकम तस्य विघातः एव संस्कारः इति। अंधकारावरण निवारणेन प्रतिबंध मुक्तम संस्कृतम इंद्रियम संस्कृतम विषयम गृह्णाति। अयमेव क्रमः ध्वनिस्फोटयोर्मध्ये विद्यते। प्रकृते ध्वनिः शब्दश्च तत्र ध्वनेः अपि संस्कारः अभीष्टः शब्दस्यापि संस्कारः अभीष्टः इष्टः। अतः ध्वनिस्फोटयोः उभयोः संस्कारः स्वीकर्तव्यः। न हि मात्र ध्वनेः संस्कारः न हि मात्र शब्दस्य संस्कारः किन्तु ध्वनिस्फोटयोः उभयोः संस्कारः कर्तव्यः। इदमेव प्रतिपादयति यत् यद् नवसरावादि यत् पात्रं मृत पात्रं विद्यते जलाभिषेकेण इंद्रियस्यैव संस्कारः मन्येत। इंद्रियस्यैव संस्कारः कश्चन जनः मन्यते। एवं सति विषय वैलक्षण्याभावेन अभिषिक्त सरावस्य इव अनभिषिक्त घटादेरपि गंधस्य ग्रहणं भवितव्यं किंतु न तथा भवति। यतोहि घ्राणेन्द्रियस्य संस्कृतत्व अविशेषात् घ्राणेन्द्रियस्य संस्कारः जातः। यदा घ्राणेन्द्रियस्य तादृशं घ्राणेन्द्रिये तादृशं सामर्थ्यम् उत्पादितं जातं यत् तेन गंधस्य ग्रहणं स्यात् तदा जलेन अभिषिक्तस्य सरावस्य यथा गंधस्य ग्रहणं तथा जलेन अनभिषिक्तस्य घटनिष्ठस्य गंधस्यापि ग्रहणं भवितव्यं किंतु न तथा भवति। अतः इंद्रियस्य संस्कार मात्र इंद्रियस्यैव संस्कारः इति मतं न समीचीनं भवति। मृत्तिकायाः यत् पात्रं विद्यते तस्य जलस्य अभिषेके तद् असंबद्धस्य घ्राणेन्द्रियस्य संस्कारः न सम्यक् प्रतिभाति। एवं सति यदि विषयस्यैव संस्कारः मन्यते चेत् तदा इंद्रियस्य वैलक्षण्येन अनपेक्षणात् अर्थात इंद्रियनिष्ठं यद वैलक्षण्यं तद वैलक्षण्यस्य आवश्यकत्वं न प्रतीयते। एवं सति श्लेषमादि दोष दूषितेन असंस्कृतेन घ्राणेन्द्रियेणापि यदि मात्र विषयस्यैव संस्कारः अभीष्टः भवति तदा क्रियतां विषयस्य संस्कारः संस्कृतस्य विषयस्य ग्रहणं यथा दोषरहित घ्राणेन्द्रियेण भवति तथैव श्लेष्मादि दोष दूषितेन असंस्कृतेन घ्राणेन्द्रियेणापि सरावादिनिष्ठस्य गन्धस्य ग्रहणं भवितव्यम्। यतोहि उदकेन तस्य विषयस्य संस्कारः जातः संस्कारे न कश्चन भेदः संस्कृतत्वाविशेषात्। एवं रीत्या मात्र विषयस्य संस्कारेऽपि दोषः इंद्रियस्यैव संस्कारे अपि दोषः अर्थात इंद्रियस्यैव संस्कारः इत्यस्मिन् पक्षे यथा दोषः तथा विषयस्यैव संस्कारः कर्तव्यः इत्यस्मिन् पक्षे अपि दोषः। एवं सति प्रतिपत्ति वैलक्षण्याय ज्ञान वैलक्षण्याय विषयेन्द्रिययोः
द्वयोरपि संस्कारः स्वीकर्तव्यः। दृश्यते अपि अनुभूयते अपि यद् सूर्यस्य यः यत् तेजः तेन तेजसा घटादि विषयस्य चक्षुरेन्द्रियस्य च उभयोः संस्कारः भवति। एवं सति चक्षुरेन्द्रियं तैजसं प्राप्य, चक्षुरेन्द्रियं प्रकाशं प्राप्य तैजसं प्राप्य तेन तेजसत्वेन स्वरश्मिभिः विषयं संप्राप्य प्रत्यक्षं जनयति, न तु अप्राप्यकारित्वं। यच्च इंद्रियं विषयं न प्राप्नोति, विषयाप्राप्तेः प्रतिबंधकं किमपि स्यात्, अंधकारः स्यात्, अन्यद्वा किमपि कारणं स्यात्। यदि इंद्रियं विषयं न प्राप्नोति चेत प्रत्यक्षं न जनयति। एवं सति अंधकारावरणे चक्षुषा असन्निकृष्टस्य विषयस्य चाक्षुष प्रत्यक्षं न जायते। यदा तु अंधकारावृतं भवति चक्षुः, विषयश्च अंधकारास्थः, तदा चक्षुषः रश्मयः अंधकारावरणेन प्रतिबद्धा विषयेण चक्षुसंबंधम् आधातु समर्था भवन्ति। एवंच स्वरश्मिद्वारा विषयेण असन्निकृष्टं चक्षुः प्रत्यक्ष जनने न हि भवति समर्थम। तात्पर्य उदाहरणमिदमस्ति, यद् विषयः प्रकाशे विद्यते, मनुष्यः जनः तु अंधकारे स्थितः अस्ति। यतोहि शरीर संबंधी अतीन्द्रियमिन्द्रियम्, इंद्रियाणां संबंधः शरीरेणैव सह भवति। शरीरं व्यतिरिच्य इंद्रियाणां संबंधः न भवति। एवं सति इंद्रिय संबद्ध युक्तं शरीरं या कश्चन जनः मनुष्यः अंधकारे स्थितः अस्ति, विषयश्च प्रकाशे अस्ति। मनुष्यः अंधकारे स्थितः सन्नपि प्रकाशे स्थितं विषयं पश्यति। कारणमिदमेव कारणमिदमेव विद्यते यद् आलोको हि विषयेन्द्रिययोः सन्निकर्षे यत् प्रतिबंधकम् आवरणं तस्य आवरणस्य अपनयनं करोति। एवं तयोः स्वरूपं संस्करोति। आलोक प्रकाश संस्कृतं चक्षुः, आलोक संस्कृतम् अनुद्भूतं रूपं घटादि विषयं गृह्णाति। एवमेव ध्वनिस्फोटयोर्मध्ये विद्यते। ध्वनिना संस्कृतं यत् श्रोत्रेन्द्रियं, ध्वनिना श्रोत्रेन्द्रियस्य संस्कारः कर्तव्यः, अथ च शब्दस्यापि संस्कारः कर्तव्यः।
अत्र संस्कारकः विद्यते ध्वनिः। एवं सति ध्वनिना शब्दस्य श्रोत्रेन्द्रियस्य च उभयोः संस्कारः कर्तव्यः। यदा उभयोः संस्कारः भवति, ध्वनिना यदा श्रोत्रेन्द्रिय शब्दयोः उभयोः संस्कारः भवति, तदा ध्वनिना संस्कृतं श्रोत्रेन्द्रियं तेन संस्कृतं व्यक्तं स्वविषयं शब्दं गृह्णाति। शब्दस्य संस्कारः कः अस्ति? व्यक्तत्वं। तस्य व्यक्तरूपत्वमेव तस्य संस्कारः। शब्दस्य संस्कारः किमस्ति? तो शब्दस्य व्यक्तरूपत्वमेव एव संस्कारः सः। श्रोत्रेन्द्रियस्य कः संस्कारः? सम्यक् ध्वनेः श्रवणं स्यात्। एवं ध्वनि संस्कृतः एव आन्तरः यः शब्दः विद्यते, बुद्धिगुहायां सन्निविष्टः आन्तरः शब्दः वीचितरङ्गन्यायेन कदम्बमुकुलन्यायेन वा श्रोत्रदेशम् उपगतः गृह्यते। एवं घटध्वनि संस्कृतेन श्रोत्रेण घटः एव गृह्यते, न पटः गृह्यते। यदि ध्वनिना उभयोः संस्कारः न स्यात्, इन्द्रियस्य विषयस्य वा, तदा कदाचित् घटशब्दोच्चारणे पटस्य, पटशब्दोच्चारणे घटस्य श्रवणं भवितव्यं, किन्तु तथा न भवति। अतः वैयाकरणानाम् इदमेव मतं यद् ध्वनिना संस्कारः भवति, येन ध्वनिना संस्कारः भवति। संस्कारविषयः ध्वनिसंस्कारविषयः विद्यते श्रवणेन्द्रियम् अथ च शब्दः इति। एवं सति उभयोः संस्कारः कर्तव्यः इति सिद्धान्तः आगतः इति। अद्याहम् अत्रैव विरमामि। भवतां समेषां धन्यवादाः। अद्य एका संगतिः जाता यद् कारिका संख्यायाम् अग्रिमा कारिका भवितव्या, किन्तु मया पूर्वा एव कारिका लिखिता सूचनायाम्। अतः कारिका 80 कारिका च 81 इति तस्य संशोधनीयः संयोजकमहोदयः। धन्यवादाः। समेषां कृते अहं हृदयेन अभिनन्दनं करोमि। नमो नमः। धन्यवादाः।